तत्वार्थ सूत्र पहलो अध्याय। सम्यक दर्शन ज्ञान चारित्राणि मोक्ष मार्ग तत्वार्थ श्रद्धानं सम्यक दर्शनम तन्निसर्गा दधिगमाद्वा जीवा जीवाश्रव बंध संवर निर्जरा मोक्षास्तत्वं नाम स्थापना द्रव्य भावस्तन्यासः प्रमाण नयैरधिगमः निर्देश स्वामित्व साधनाधिकरण स्थिति विधानतः सत्संख्या क्षेत्र स्पर्शन कालांतर भावाल्प बहुत्वैश्च मति श्रुतावधि मनः पर्याय केवलानि ज्ञानम तत्प्रमाणे आद्ये परोक्षम प्रत्यक्षमन्यत् मतिः स्मृतिः संज्ञा चिंताभिनिबोध इत्यनर्थान्तरम् तदिन्द्रिया निन्द्रिय निमित्तम् अवग्रहेहा पायधारणाः बहुबहुविध क्षिप्रा निसृता संदिग्ध ध्रुवाणां क्षेत्राणाम् अर्थस्य व्यञ्जनस्यावग्रह न चक्षुरनिन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वयनेक द्वादश भेदं द्विविधोवधिः भवप्रत्ययो नारकदेवानां यथोक्तनिमित्तः षड्विकल्पः शेषाणां ऋजु विपुलमति मनः पर्यायः विशुद्धय प्रतिपाताभ्यां तद्विशेषः विशुद्धि क्षेत्रस्वामी विषयेभ्यो वधि मनः पर्याययोः मतिश्रुतयोर्निबन्धः सर्वद्रव्येष्व सर्वपर्यायेषु रूपेष्ववधेः तदनन्तभागे मनः पर्यायस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्ना चतुर्भ्यः मतिश्रुतावधो वधयो विपर्ययश्च सदसतोर विशेषाद्य दृच्छोपलब्धे ऋन्मत्वत् नैगम संग्रह व्यवहार ऋजुसूत्र शब्दानयाः आद्य शब्दौ द्वित्रिभेदौ